ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृता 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 ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्
पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुर्य शुकरा शनिराहु केतवः सर्वे ग्रहाः शान्तिकरा भवन्तु ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुर्य शुकरा शनिराहु केतवः सर्वे ग्रहाः शान्तिकरा भवन्तु ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुर्य शुकरा शनिराहु केतवः सर्वे ग्रहाः शान्तिकरा भवन्तु ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुर्य शुकरा शनिराहु केतवः सर्वे ग्रहाः शान्तिकरा भवन्तु मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुर्य शुकरा शनिराहु केतवः सर्वे ग्रहाः शान्तिकरा भवन्तु ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुर्य शुकरा शनिराहु केतवः सर्वे ग्रहाः शान्तिकरा भवन्तु मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुर्य शुकरा शनिराहु केतवः सर्वे ग्रहाः शान्तिकरा भवन्तु ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् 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 ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान्